सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं कस्मिंश्चित् नगरे कश्चन नृपः आसीत्। सः अतीव दयावान् न्यायप्रियः च। तस्य राज्ञी अपि तादृशी एव आसीत्। तौ स्वप्रजानान् पुत्रान् इव प्रीत्या पालयतः। नृपस्य प्रासादसमीपे एकः आम्रवृक्षः आसीत्। तस्य फलानि अत्यन्तमधुराणि रसपूर्णानि च भवन्ति स्म। यः कोऽपि जनः आम्रं याचते चेत् नृपः तस्मै दानाय सहर्षम् आम्रं ददाति स्म। एकदा राज्ञ्याः दासी नृपं स्वमात्रे एकम् आम्रफलम् आयाचत। नृपः प्रसन्नतया तस्यै फलं दत्तवान्। तस्य फलस्य खादनेन सा वृद्धा अतीव सन्तुष्टा अभवत्। ततः आरभ्य दासी प्रतिदिनम् अपि एकैकम् आम्रं नीत्वा मात्रे ददाति स्म। एकदा दास्याः माता सा वृद्धा चिन्तितवती, सः आम्रवृक्षः मम गृहस्य उद्याने भवतु इति। अतः सा मूर्खा द्वौ मल्लौ आहूय आज्ञापितवती, भवन्तं येन केन प्रकारेण तम् आम्रवृक्षं कर्तयित्वा मम उद्याने आरोपयताम्, अहं तदर्थं भूरि धनं दास्यामि इति। तौ मल्लौ तस्याः मूर्खतां ज्ञात्वापि धनाशया तत् कार्यम् अङ्गीकृतवन्तौ। परस्मिन् दिने रात्रौ यदा प्रासादे सर्वे शयनं कुर्वन्ति स्म, तदा तौ मल्लौ उद्यानं प्रविश्य आम्रवृक्षस्य कर्तनम् आरब्धवन्तौ। नृपः तं शब्दं श्रुत्वा उत्थाय बहिः आगतवान्। मल्लौ दृष्ट्वा सैनिकानां द्वारा तयोः बन्धनं कारितवान्। ततः तौ पृष्टवान्, भवन्तौ किमर्थम् ईदृशम् अकार्यं कृतवन्तः इति। तौ वृद्धायाः आज्ञया एवं क्रियते इति उक्तवन्तौ। नृपः तदा एव स्वसैनिकान् आदिष्टवान्, वृक्षाम् अत्र आनयतु इति। किञ्चित् कालानन्तरं सैनिकैः दास्याः माता सा वृद्धा तत्र आनीता। नृपः तस्यै अक्रुध्यत्, ताम् उक्तवान् च, मूर्खे, छिन्नः आम्रवृक्षः न प्ररोहति, सः व्यर्थः भविष्यति, न तु भवती आम्रफलं लप्स्यते, न वा अहम् किमर्थम् एतादृशमकार्यं कारयति इति। तदा वृद्धा साश्रुश्लोचना उक्तवती, मम मनसि लोभः उत्पन्नः। अहं चिन्तितवती यत् आम्राणि विक्रीय धनं सम्पादयामि इति। एतत् श्रुत्वा नृपः उक्तवान्, भवती प्रतिदिनम् आम्रस्य अष्टीलाः सङ्गृह्य स्वगृहसमीपे भूमौ आरोपयतु। प्रतिदिनं तत्र जलसेचनम् अपि करोतु। एतदेव भवत्याः दण्डनम्। किञ्चित् कालानन्तरं तत्र यानि आम्राणि भविष्यन्ति तानि सर्वाणि भवत्याः एव। भवती तानि विक्रीय धनं सम्पादयतु। पुनः कदापि अन्यगृहेभ्यः वृक्षाणां चौर्यं न करोतु इति। एतत् श्रुत्वा सा वृद्धा नृपस्य चरणयोः पतित्वा क्षमायाचनां कृतवती। चिन्तितवती च यत् नृपः मह्यं दण्डनं न दत्तवान्, अपि तु मम कल्याणमेव कृतवान् इति। अतः सा प्रसन्नमनसा गृहं प्रति प्रस्थितवती।